31வது தசகம் त्रिविक्रमस्वरूपम् सान्द्रानन्दा रागम्। प्रीत्या दैत्यः तव तनुमः प्रेक्षणात् सर्वतापि स्वामाराध्यन् अजितरचयन्नञ्जलिं सञ्जगात मत्तः किं ते समभिलषितं विप्रसूनो वदत्वं व्यक्तं भक्तं भवनम् अवनीं वापि सर्वं प्रदास्ये तामक्षीणां बलिकिरम् उपाकर्ण्य कारुण्यपूर्णोऽपि अस्योत्सेकं समयितुमनाः दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामासि तत्त्वं सर्वं देहीति तु निगदिते कस्य हास्यं न वा स्यात् विश्वेशं मां त्रिपथमिह किं याचसे पालयस्त्वं सर्वां भूमिं वृणु किमु मुने यालभत्वं सतृप्त्यन् यस्माद्दर्पात् त्रिपथपुरी ऊर्ध्यक्षमः क्षेभवातान् बत्तञ्चासवगमत् अत तर्होऽपि कठोपशान्तैः पादत्रय्यायति न मुदितो विष्टभैर्नापि तुष्येत् इत्युक्तेऽस्मिन् वरद भवते तातु कामे ततोऽयं दैत्याचार्यः तव खलु परीक्षार्थिनः प्रेरणार्थं मामातेयं हरिरयमिति व्यक्तमेवाबभाषे याचत्येवं यति स भगवन् पूर्णकामोऽस्मि सोऽहं दास्याम्येव स्थिरमिति वदन् काव्यसप्तोऽपि दैत्यः विन्ध्यावल्या निजदयितया तत्तपात्याय तुभ्यं चित्रं चित्रं सकलमपि स प्राप्य तोयपूर्वं निस्सन्देहं तिथिकुलपतौ त्वय्यशेषार्पणं तत् व्याधन्वाने मुमुचु ऋषयः सामराः पुष्पवर्षं दिव्यं रूपं तव च तदितं पश्यतां विश्वभाजाम् उच्चैरुच्चैरवृत तवतीकृत्य विश्वाण्डपाण्डं त्वत्पादाग्रं निजपदकथं पुण्डरीकोद्भावसौ पुण्डितो यैः यसि च अबुनात् निर्जलं विश्वलोकान् हर्षोत्कर्षात् सुबहूननृते केसरैः उत्सवे मेऽस्मिन् भेरिं निघ्नन् भुवनमचरत् जाम्बवान् भक्तिशाली तावद्दैत्यः त्वनुमतिं नृते भर्तु आराब्धयुक्ताः देवो वेदैः भवतनुचरैः शङ्कता पङ्गमाभन् कालात्मायं वसति पुरतो यद्वसात् प्राग्जिता स्मः किं वो युक्तैः इति किल इति बलिकिरा तेतपादायलमापुः पाशैर्बत्तं पथिकपतिना दैत्यमुच्चैरवातीः तार्तीकं दिशमपदं खिन्न विश्वेश्वरोऽसि पादं मूर्ध्नि प्रणय भगवन्नित्यकम्बं वदन्तं प्रह्लादस्त्वं स्वयमवगतो मानयन् असद्वीं त्वं तर्पोचित्तै विहितमखिलं दैत्यसिद्धोऽसि पुण्यै लोकस्तेस्तु तिरिदिवविजयी वासवत्वं च पश्चात् मस्या सायुज्यं भज च पुनरिति अन्वगृह्णा बलिं तं विप्रैः सन्दानितव मगमवरः पाहि वातालयेश। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।